श्रीगुरुभ्यो नमः। मायाकल्पितमातृतामुखमर्षाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशुकोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। एतावता पक्षविषयकः विचारः परिसमाप्तः वर्तते। विमतं मिथ्या दृश्यत्वात् जडत्वात् परिच्छिन्नत्वात् शुक्तिरूप्यवत् इत्यस्मिन् अनुमाने पक्षविषयकविचारं परिसमाप्य साध्यविषयकविचारं प्रति वयं गच्छन्तः स्मः। तत्र साध्यं वर्तते मिथ्यात्वमिति। तद्मिथ्यात्वं कीदृशं, मिथ्यात्वलक्षणं किम् इति प्रश्ने कृते तत्र अन्येषु ग्रन्थेषु तत्त्वप्रदीपिकादिषु ग्रन्थेषु यदुक्तं लक्षणं तदेव हि इह सङ्गृहीतं वर्तते। तत्र पञ्चमिथ्यात्वलक्षणानि सङ्गृहीतानि वर्तन्ते। तत्र प्रथमं लक्षणम् इत्थं वर्तते, सदसत्व अनधिकरणत्वम् इति। सदसत्व अनधिकरणत्वम् इत्यत्र अनधिकरणत्वं नाम अभावः इत्यर्थः। तर्हि सदसद् अभावः इत्यर्थः आगतः। सदसत्व अनधिकरणत्वं सदसत्व अभावः सदसदभावः इति एवं स्थिते अयम् अर्थः समासभेदेन भिद्यते। तत्र कर्मधारये समासे कृते सत्वविशिष्ट असत्वाभावः इत्यर्थः प्राप्यते। अर्थात् सत् च असौ असच्च सदसत्, तस्य भावः सदसत्वं, तस्य अभावः सदसत्वाभावः, अर्थात् सत्वविशिष्ट असत्वाभावः इत्यर्थः आगतः। एवं इतरेतरद्वन्द्वसमासमाश्रित्य यदि सदसदभावः नाम कः इत्ययं चिन्त्यते चेत् तदानीं सत्वात्यन्ताभाव असत्वात्यन्ताभावरूपं धर्मद्वयम् इति अर्थः सिद्ध्यते। अर्थात् सच्च असच्च सदसति, तयोः भावः सदसत्वं, तस्य अभावः सदसत्वाभावः इति। अर्थात् सत्वात्यन्ताभाव असत्वात्यन्ताभावरूपं धर्मद्वयम् इति द्वितीयः विकल्पः। तृतीयः विकल्पः अस्मिन्नेव समासे विशेषणविशेष्यभावं पुरस्कृत्य कृतः विकल्पः वर्तते। सत्वात्यन्ताभावत्वे सति असत्वात्यन्ताभावरूपं विशिष्टम् इति। एवञ्च सत्वविशिष्ट असत्वात्यन्ताभावः प्रथमः विकल्पः, सत्वात्यन्ताभाव असत्वात्यन्ताभावरूपधर्मद्वयम् इति द्वितीयः विकल्पः, सत्वात्यन्ताभावत्वे सति असत्वात्यन्ताभावरूपं विशिष्टम् इति तृतीयः विकल्पः। एवं विकल्पान् प्रदर्श्य इतः परं विकल्प्य दूषणम् आरभ्यते। तत्र प्रथमः विकल्पः न भवितुमर्हति। कुतः न भवितुमर्हति इत्युक्ते अभावज्ञानं प्रति प्रतियोगिज्ञानं नितान्तम् अपेक्षितम् इति नियमानुरोधेन, अथवा अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणम् इति नियमानुरोधेन प्रकृते सदसत्वाभावः इत्यत्र अथवा सत्वविशिष्ट असत्वाभावः इत्यत्र अभावस्य ज्ञानम् अपेक्षितम् इत्युक्ते तत्र प्रतियोगिनः ज्ञानं नितान्तम् अपेक्षितम्। अर्थात् सत्वविशिष्ट असत्वम् इति प्रतियोगी भवति, तस्य ज्ञानं नितान्तम् अपेक्षितं। परन्तु सत्वविशिष्ट असत्वम् इति यः पदार्थः सः कुत्रापि प्रसिद्धः एव न वर्तते इति कृत्वा अप्रसिद्धस्य प्रतियोगिनः अभावः यः उच्यमानः, तन्निरूपकः यः अभावः उच्यमानः, सः अपि नैव भवितुमर्हति इति प्रथमः विकल्पः दूषितः इति चिन्त्यते चेत् तत्रैव द्वैतिनः अपि समुपतिष्ठन्ते। यत् द्वैतिनां मते अप्रसिद्धप्रतियोगिका अभावं द्वैतिनः तावत् अप्रसिद्धप्रतियोगिका अभावम् इच्छन्ति। तस्मात् कारणात् तेषां मते विशिष्टाभावसाधनेन अप्रसिद्धप्रतियोगिका अभावं ते साधयन्ति इति कृत्वा तेषां मते
सत्त्वविशिष्ट असत्त्वात्यन्ताभावः वक्तुं शक्यते इति जायते। यदि एवं रूपेण साधनपुरस्सरं यदि सत्त्वविशिष्ट असत्त्वात्यन्ताभावः साध्यते तर्हि इदञ्च अनुमितेः प्रागेव सिद्धम् इति कृत्वा सिद्धसाधनम् इति दोषः। तस्मात् कारणात् कथञ्चित् अप्रसिद्धप्रतियोगिक अभावम् अभ्युपगत्य अपि अत्र प्रथमः विकल्पः साधयितुं न शक्यते इति स्थितं। तथा च सत्त्वविशिष्ट असत्त्वात्यन्ताभावः इति यः विकल्पः प्रथमः सः एतावता दूषितः। तर्हि द्वितीयः विकल्पः सङ्गच्छते वा इति पश्यामः। तत्र द्वितीयः विकल्पः वर्तते सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपं धर्मद्वयमिति। अत्रापि विकल्प्यदूषणं क्रियमाणं वर्तते इति कृत्वा इदानीं द्वितीयस्यापि विकल्पस्य दूषणं क्रियते। तत्र आरम्भतः व्याघातः इति दोषः। व्याघातो नाम असामानाधिकरण्यमिति एकः दोषः। प्रकृते सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपं धर्मद्वयम् इति लक्षणं वर्तते। तत्र व्याघातः इत्युक्ते असामानाधिकरण्यमिति अर्थः। प्रकृते सत्त्वात्यन्ताभावो नाम असत्त्वमित्यर्थः, असत्त्वात्यन्ताभावो नाम सत्त्वम् इत्यर्थः। तर्हि सत्त्वासत्त्वयोः उभयोः क्वचित् एकस्मिन् स्थाने समावेशः भवितुमेव नार्हति इति कृत्वा व्याघातः अर्थात् असामानाधिकरण्यम् इति दोषः भविष्यति। तस्मात् कारणात् प्रथमतया व्याघातः दोषः अक्षिप्तः। द्वितीयः दोषः वर्तते ब्रह्म निर्धर्मकम् इति कृत्वा सत्त्वं वा असत्त्वं वा कोऽपि धर्मः ब्रह्मणि भवितुं नार्हति। अर्थात् सत्त्वं भवितुं नार्हति इति कृत्वा सत्त्वात्यन्ताभावः वर्तते, असत्त्वं भवितुं नार्हति इति कृत्वा असत्त्वात्यन्ताभावः वर्तते। तथा च सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपं धर्मद्वयं ब्रह्मणि आगतं। तावता ब्रह्मणः मिथ्यात्वं साध्यते वा इति चेत् नास्ति। कुतः इत्युक्ते सद्रूपत्वात् इति एकः हेतुः उक्तः। एवं यथा ब्रह्मणि सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपं धर्मद्वयं वर्तते चेदपि सद्रूपत्वात् ब्रह्मणः यथा मिथ्यात्वं नास्ति, तद्वत् प्रपञ्चस्यापि सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपं धर्मद्वयं भवतु, तावता तस्य मिथ्यात्वं प्रपञ्चस्य मास्तु इति। एवम् उद्देश्यसिद्धिं विना साध्यस्य पक्षे पर्यवसानरूप अर्थान्तरम् इति दोषः भविष्यति। तस्मात् द्वितीयः दोषः जातः अर्थान्तरम् इति। इतः परं तृतीयः दोषः प्रदर्श्यते। तृतीयः दोषः वर्तते साध्यवैकल्यमिति। अर्थात् साध्याभाववान् दृष्टान्तः एव साध्यवैकल्यम्। साध्यं वर्तते सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपं धर्मद्वयम्। एतद्धर्मद्वयं दृष्टान्ते शुक्तिरूप्ये न वर्तते इति इदानीं साध्यते। शुक्तिरूप्ये सत्त्वात्यन्ताभावो नाम असत्त्वम् अर्थात् बाध्यत्वं वर्तते चेदपि असत्त्वात्यन्ताभावरूपं सत्त्वम् अर्थात् अबाध्यत्वं तु शुक्तिरूप्ये नास्ति। तस्मात् कारणात् सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयं शुक्तिरूप्ये दृष्टान्ते न वर्तते इति कृत्वा साध्यवैकल्यम् इति दोषः अत्र भविष्यति। एवं रूपेण द्वितीये विकल्पे सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयम् इत्यस्मिन् पक्षे त्रयः दोषाः सञ्जाताः वर्तन्ते। प्रथमतया व्याघातः इति दोषः, द्वितीयं तु अर्थान्तरमिति दोषः, तृतीयः दोषः साध्यवैकल्यम् इति। इतः परं तृतीयः यः विकल्पः वर्तते सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयम् इति द्वितीयः विकल्पः जातः। तृतीयः विकल्पः विशेषणविशेष्यभावकृतः वर्तते। तृतीयः विकल्पः कः इत्युक्ते
सत्त्वात्यन्ताभावविशिष्टम् अथवा सत्त्वात्यन्ताभाव सत्त्वात्यन्ताभाववत्वे सति असत्त्वात्यन्ताभावरूपं विशिष्टम् इति तृतीयः विकल्पः वर्तते। एतस्मिन्नपि तृतीये विकल्पे पूर्वत्र द्वितीये विकल्पे ये च दोषाः सञ्जाताः व्याघातः अर्थान्तरं साध्यवैकल्यं चेति ते एव दोषाः इहापि तृतीये विकल्पे सम्भवन्ति इति तृतीयोऽपि विकल्पः दूषितः एव। एवं प्रथमः द्वितीयः तृतीयः इति विकल्पाः ये ये दत्ताः ते सर्वेपि दूषिताः वर्तन्ते। इतः परं सिद्धान्तपक्षः निरूप्यते। सत्त्वात्यन्ताभाव असत्त्वात्यन्ताभावरूपधर्मद्वयम् इति विवक्षायां ये च दोषाः प्रदर्शिताः व्याघातादयः ते न सन्ति इति इतः परं निरूपणं क्रियते इति सिद्धान्तभागम् अग्रिम वाय्स् मध्ये पश्यामः।